दुर्गायै नमः। अथ श्रीदुर्गासप्तशती प्रथमोऽध्यायः। विनियोगः। ॐ प्रथमचरितस्य ब्रह्मा ऋषिः, महाकाली देवता, गायत्री छन्दः, नन्दाशक्तिः, रक्तदन्तिका बीजम्, अग्निस्तत्त्वं, ऋग्वेदः स्वरूपं, श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। ध्यानम्। ॐ खड्गं चक्रगदेषु चाप परिगाञ्चूलं भुशुण्डिं शिरः शङ्खं सन्दधतीं करस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमाश्च पाददर्शकां सेवे महाकालिकां यामस्तोत्स्वपिते हरो कमलजो हन्तुं मधुं कैटभम्। ॐ नमश्चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच। सावर्णिः सूर्यतनयो यो मनुः कथयत्यष्टमनीशामय तदुत्पत्तिं विस्तरादगततो मम महामायानुभावेन यथा मनवन्तराधिपः स बभूव महाभाग सावर्णस्तनयो रविः स्वारोचिषन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पाल्यतः सम्यक् प्रजाः पुत्रानिवोरसान् बभूवुः शत्रवो भूपाः कोलाविध्वंसिनस्तथा तस्य तेरभवत युद्धम् अतिप्रबलदण्डिनः न्यूनेरपि सतेरयुद्धे कोलाविध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तेस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापरतं तत्रापि स्वपुरे ततः ततो मृगया व्याजेन रतस्वाम्यः स भूपतिः एकाकी हयमारुह्य जगाम गहनं वनं स तत्राशमद्राशीद द्विजवर्यस्य मेधसः प्रशान्तश्वापदाकीर्णं मुनिशिष्योपशोभितं तस्थौ कञ्चित् सकालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरमस्तस्मिन् मुनिवराश्रमे सोचिन्तय तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वेह पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसद्व्रतैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ति सदा मदः मम वैरिवशं यातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजने अनुवृत्तिं ध्रुवं त्यज्य कुर्वन्त्य अन्यमहीव्रताम् असम्यग्व्ययशीलेस्ते कुर्वृद्धिभिः सततं व्ययम् सञ्चितः सोत्तिदुःखेन क्षयं कोशो गमिष्यति एतञ्चन्यञ्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे विषयमेकं ददर्श सः सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेऽत्र कः स शोक इव कस्मास्त्वं दुर्मना इव लक्ष्यसे इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोदितम् प्रत्युवाच सतं वेश्यः प्रश्रयावनतो नृपम् वेश्य उवाच समाधिर्नाम वेश्योऽहम् उत्पन्नो धनिनां कुले पुत्रदारेर्निरस्तश्च धनलोभाद् साधुभिः विहीनश्च धनिर्दारेः पुत्रैरादाय मे धनं वनमप्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेदमि पुत्राणां कुशलाकुशलात्मिकां
प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः। किं नु तेषां गृहे क्षेमं किं नु साम्प्रतं, कथं ते किं नु सद्व्रता दुर्व्रताः किं नु मे सुताः। राजोवाच येरनिरस्तो भवाल्लुब्धे पुत्रदारादिभिर्धने, तेषु किं भवतः स्नेहम् अनुबध्नाति मानसम्। वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः, किं करोमि न बध्नाति मम निष्ठुरतां मनः। येह संत्यज्य पितृस्नेहं धनलुब्धेर्निराकृतः, पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः। किमेतन्नाभिजानामि जानन्नपि महामते, यत् प्रेमप्रवणं चित्तं विगुणेष्वपि बन्धुषु, तेषां कृते मे निःश्वासो दौर्मन्यस्यं च जायते। करोमि किं यन्मनस्तेष्व प्रीतिषु निष्ठुरम्। मार्कण्डेय उवाच ततस्तो सहितो विप्र तं मुनिं समुपस्थितो, समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः। कृत्वा तु तो यथान्यायं यथार्थं तेन संविदम्, उपविष्टो कथा काश्चिञ्चक्र तुर्वैश्य पार्थिवो। राजोवाच भगवस्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत्, दुःखाय यन्मे मनसः सचितायत्ततां विना। मम त्वं गतराज्यस्य राज्ञेष्वखिलेष्वपि, जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमः। अयं च निकृतः पुत्रैर्दारैर्भृत्यैः तथोचितः, स्वजनेन च संन्यक्तेषु हार्दि तथाप्यति। एवमेष तथाहं च द्वावप्यत्यन्तदुःखितो, दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसो। तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि, ममस्य च भवत्येषा विवेकान्धस्य मूढता। ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे, विषयश्च महाभाग याति चैवं पृथक् पृथक्। दिवान्धाः प्राणिनः केचित् रात्रावन्धास्तथा परे, केचिद्वा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः। ज्ञानिनो मनुजः सत्यं किं तु तेन हि केवलं, यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः। ज्ञानं च तन्मनुष्याणां यतेषां मृगपक्षिणां, मनुष्याणां च यतेषां तुल्यमन्य तथोभयो। ज्ञानेऽपि सति पश्येतान् पतङ्गाच्छावचंचुषु, कन्मोक्षाद्रतान्मोहात् पीड्यमानानपि क्षुधा। मानुषा मनुजव्याघ्र साभिलाषाः सुतान् प्रति, लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि। तथापि ममतावर्ते मोहगर्ते निपातिता, महामायाप्रभावेन संसारस्थितिकारिणां। तन्नात्र विस्मयः कार्यो योगनिन्द्रा जगत्पतेः। महामाया हरिश्चैषा तया सम्मोहते जगत्, ज्ञानिनामपि चेतांसि देवी भगवती सा। बलादाकृष्य मोहाय महामाया प्रयच्छति, तया विसृज्यते विश्वं जगदेतच्चराचरम्। शेषा प्रसन्ना वरदा नृणां भवति मुक्तये, सा विद्या परमा मुक्तेर्हेतुभूता सनातनी। संसारबन्धहेतुश्च
शेव सर्वेश्वरेश्वरी। राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्म्याश्च किं द्विज। यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वतो ब्रह्मविदां वर। ऋषिरिवाच नित्येव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयता मम। देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते। योगनिन्द्रां यदा विष्णुर्जगत्येकार्न विकृते आस्तिर्यशेषं भजत्कल्पान्ते भगवान् प्रभुः तदा द्वावसुरो घोरो विख्यातो मधुकैटभो विष्णुकर्णमलोद्भूतो हन्तुं ब्राह्मणमुद्यतो स नाभिकमले विष्णुः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरोच्चग्नो प्रसुप्तं च जनार्दनं तुष्टावयोगनिन्द्रां ताम् एकाग्रहृदयस्थितः विबोधनार्थाय हरेर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोर्तुलां तेजसः प्रभु। ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि षट्कारः स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्य विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतपाल्यते देवी त्वमत्यन्ते च सर्वदा विसृष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संरतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवती महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बौद्धलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः शान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाण भुषुण्डी परिगायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वद्वतिसुन्दरी परा पराणां परमा त्वमेव परमेश्वरी यत्किञ्चित् क्वचित् वस्तु सत्सद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्सृष्टा जगत्पात्यति यो जगत् सोऽपि निद्रावशं नीतः कस्त्वं स्तोतुमहेश्वर विष्णुः शरीरग्रहणं हमिशान एव च कारितास्ते यतोऽतस्त्वां कः स्तोतुं शक्तिमान् भवेत् सा त्वामित्थं प्रभावे स्वेरुदारैर्देवी संस्तुता मोहयेतो दुराधर्षा वसुरो मधुकैटभो प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतो महासुरो ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णुः प्रबोधनार्थाय निहन्तुं मधुकैटभो नेत्राश्च नासिका बाहु हृदयेभ्यस्तथोरसः निर्गम्य दर्शने तस्थो ब्राह्मणो व्यक्तजन्मनः उतस्थो च जगन्नाथस्
तया मुक्तो जनार्दनः एकार्णवे हि शयन ततः सदृशे च तु मधुकैटभो दुरात्माना वतिवीर्यपराक्रमो क्रोधरक्तेशनावतुं ब्रह्माणं जनितोद्यमो समुत्थाय ततस्ताभ्यां युयुद्धे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यति बलोन्मत्तो महामायाविमोहितो उक्तवन्तो वीरोस्मतो व्रियतामिति केशवं श्रीभगवानुवाच भवेतामद्य मे तुष्टो मम पत्यावुभावपि किमेन्येन वरेणात्र एतावृत्तिव्रतं मम ऋषिर्वाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षण आवां जहीन यत्रोर्वी सलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदावृता कृत्वा चक्रेण विच्छिन्ने जगने शीर्षि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या दिव्यस्तु भूय शृणु वदामि ते ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये मधुकैटभवधो नाम प्रथमोऽध्यायः।